नमस्कारः सर्वेभ्यः। अद्य वयम् आधुनिक विषयेषु निबन्धलेखनस्य प्रकारः ज्ञास्यते। स्नातकस्तरे विभिन्न विषयेषु निबन्धानां संयोजनम् अतीव अनिवार्यं वर्तते। तर्हि आधुनिक विषयेषु निबन्धलेखनस्य एका अत्र श्रृङ्खला प्रस्तूयते। तस्य प्रथमः विषयः वर्तते मनोरञ्जनम्। अस्य कालांशस्य पाठनीयाः विषयाः भविष्यन्ति निबन्धेन आशयः, निबन्धलेखने ध्येयबिन्दवः, निबन्धस्य प्रमुखघटकाः। मनोरञ्जनम् इत्यस्मिन् विषये निबन्धलेखने ध्येयबिन्दवः। मनोरञ्जनम् इत्यस्मिन् विषये लघुनिबन्धः। उपसंहारः। अस्तु, एतेषु प्रथमं विषयम् आदाय अधुना चर्चा क्रियते। विषयः वर्तते निबन्धेन आशयः। नि उपसर्गपूर्वकात् बन्धधातौ घञ् प्रत्ययस्य योजनेन निबन्धशब्दः निष्पद्यते। यस्याशयो भवति निःशेषेण बध्यन्ते विचाराः अस्मिन्निति निबन्धः। अर्थात् एका लेखनस्य श्रृङ्खला, एका परम्परा यत्र मानवः स्वस्य विचारान् क्रमबद्धशैल्यां निरूपयति, तदेव निबन्धः। किन्तु निःशेषेण अर्थात् एकस्मिन् विषये यावन्तः विचाराः, यावन्तः बिन्दवः, यावन्तः परिचर्चाः समागच्छन्ति तेषां सर्वेषामपि क्रमबद्धनिरूपणमेव निबन्धः कथ्यते। निबन्धरचना इतिहासे महात्मना यीशुख्रीष्टस्य श्रेयं विंशतिशताब्दी क्रान्तिकारकरूपेण सम्मुखमुपतिष्ठते। अस्यां हि शताब्द्यां सर्वस्मिन्नपि भूमण्डले इतस्ततः सर्वत्रापि निबन्धरचनायाः चर्चा शिक्षितसमासे समाकर्ण्यते। अर्थात् सम्पूर्णेऽपि विश्वे सर्वत्र विभिन्नशैल्यां विभिन्नविषयेषु शिक्षितसमाजे निबन्धानां रचना क्रियते। एषा रचनापरम्परा विंशतिशताब्द्याः पूर्वं किञ्चित् न्यूना आसीत्, किन्तु अधुना ईस्वीशतकस्य विंशतिशताब्द्याम् एषा रचनापरम्परा स्वस्य उन्नतरूपं धारितवती, स्वस्य उत्कृष्टं रूपं धारितवती। अधुना शिक्षितसमाजे सर्वत्र निबन्धलेखनस्य, शोधपत्रलेखनस्य, प्रतिवेदनलेखनस्य चर्चा सर्वैरपि श्रूयते। इति शिक्षितसमाजे निबन्धरचनायाः चर्चा अस्माभिः समाकर्ण्यते। सेयं धार्मिकविषये, सामाजिकप्रसङ्गे, साहित्यक्षेत्रे, शिक्षायाः प्रचारे, वैज्ञानिके वाविष्कारे सर्वत्रापि साम्प्रतं निबन्धगुम्फनस्य सर्वतोमुखः प्रचारः दृश्यते। अर्थात् अधुना धार्मिकविषयम् आदाय विभिन्नधर्मशास्त्रिणः स्वस्वविषयान् आधारीकृत्य आत्मनः विचारान् निरूपयन्ति, विचारान् लिखन्ति, विचारान् निबन्धशैल्यां समगुम्फनं विचाराणां कुर्वन्ति, निबन्धात्मकशैल्यां। सेयं न केवलं धार्मिकक्षेत्रे एव प्रचलिता वर्तते, अपि तु सामाजिके प्रसङ्गे, साहित्यक्षेत्रे। साहित्यं पूर्वं गद्यपद्यमिश्रितं भवति स्म, अधुना ये पद्यं न कुर्वन्ति तेपि गद्यरूपं निबन्धरचनाप्रसङ्गम् आधारीकृत्य स्वकीयं विचारान् लिखन्ति। ते विचाराः एव निबन्धात्मकशैल्यां यदा आगच्छन्ति तर्हि साहित्यशास्त्रीयाः निबन्धाः कथ्यन्ते। पुनः शिक्षायाः प्रचारे शिक्षा अनिवार्या वर्तते।
सर्वेषां कृते सर्वकारेणपि शिक्षायाः अनिवार्यताम् आवश्यकतां च विज्ञाय सर्वेषां बालकानां कृते शिक्षायाः अनिवार्यता निश्चिता वर्तते, शिक्षायाः अधिकारः निश्चितः वर्तते। अतः शैक्षिकप्रचारेषु अपि निबन्धात्मकशैल्याम् उद्बोधनं लेखनं पुनः समाचारपत्रेषु पत्रिकासु तस्य प्रकाशनम् इत्यादिकं प्रचलितं वर्तते। शिक्षायाः प्रचारार्थमपि निबन्धस्य लेखनं जायते। पुनः वैज्ञानिके वा आविष्कारे, किमपि वैज्ञानिकं नूतनं तथ्यं यदा आविष्क्रियते तस्य प्रतिवेदनमपि निबन्धात्मकशैल्यां लिख्यते, तस्य प्रतिवेदनलेखने निबन्धस्य उपयोगः क्रियते। इत्थं सर्वत्रापि साम्प्रतं निबन्धशमगुम्फनस्य सर्वतोमुखः प्रचारः परिदृश्यते। सर्वेषु क्षेत्रेषु, धार्मिकक्षेत्रं स्यात्, सामाजिकक्षेत्रं स्यात्, साहित्यिकक्षेत्रं स्यात्, शैक्षिकक्षेत्रं स्यात्, वैज्ञानिकं क्षेत्रं स्यात्, सर्वत्रापि निबन्धलेखनस्य एका परम्परा अधुना सरति दृश्यते अस्माभिः। निबन्धलेखने केचन ध्येयबिन्दवः भवन्ति, सर्वैरपि यथा तथा आत्मनः विचाराणां प्रस्तुतिः क्रियते, तद् निबन्धः न कथ्यते, अपि तु निबन्धलेखनस्य कापि परम्परा भवति। केचन विषयाः भवन्ति, तान् तेषां ध्यानं दत्त्वा एव निबन्धस्य लेखनं करणीयम्। अतः अत्र निबन्धलेखने ध्येयबिन्दवः के सन्ति तत् पश्यामः। प्रथमः वर्तते विरामविच्छेदौ ध्यानं देयम्। प्राचीनपरिपाटी आसीत् यद् अक्षराणां पङ्क्तौ मध्ये स्वल्पी अपि विच्छेदो न भवति स्म, मौक्तिकस्रजमिव सा वर्णपरम्परा आरम्भात् अन्तपर्यन्तम् एकधारा भवति स्म। तस्याः निबन्धलेखनपरम्परायाः यथा स्रज् भवति माला, तथैव वर्णानाम् इयं परम्परा अपि साक्षात् चलति स्म, आदितः आरभ्य अन्तं पर्यन्तं, कुत्रचिदपि विच्छेदः न भवति स्म। परं सीयं सरणिं वर्तमानयुगे भ्रमपूर्णा सिद्ध्यति। इदानीं हि पदच्छेदपूर्वको लेखः एव सामान्यैः जनैः आद्रियते। अतः अस्माभिः अधुना वर्तमानकाले निबन्धलेखनपरम्परायां विरामविच्छेदानां ध्यानं देयम्। कुत्र विरामः अपेक्षते, कुत्र विच्छेदः अपेक्षते, साक्षात् एका एव सरणिः न भवेत् इति अस्माभिः ध्येयम्। पुनः सन्धिविषये, सन्धिविषयेपि बहु विचारणीयं भवति। सन्धिः किं भवति? परः सन्निकर्षः संहिता, ययोः वर्णयोः परस्परं सन्निकटत्वं भवति, तेषु सन्धिः भवति। अतः सन्धिविधाने अस्माभिः ध्येयं यत्र आवश्यकता भवति तदा एव सन्धिः करणीया, नो चेत् पृथक् पृथक् यदि शब्दाः सारल्येन सामान्यजनानां पार्श्वे गच्छेयुः चेद् उत्तमं भवेत्। तेन तेषां विचारस्य तत्र प्रस्फुट प्रतिपत्तिः दृश्यते लेखकानाम्। अपि तु यत्र साक्षात् विरामविच्छेदादिरहितं सन्धियुक्तं पदानि आगच्छन्ति तत्र केवलं तत्र विद्वत्तायाः प्रदर्शनमेव मन्तुं शक्यते, सामान्यजनाः कदाचित् तावत् अवगन्तुं विषयं न पारयन्ति। अतः सन्धिविषये अपि अस्माभिः ध्यानं देयम्। पुनः चिह्नविचारः, पूर्णविरामः, वाक्यस्य पूर्णतया अवसाने सरलवाक्यैकारं सरलरेखैकारं तदिदं चिह्नं प्रयुज्यते, पूर्णविरामः। यदा वाक्यस्य पूर्तिः भवति तदा तादृशं चिह्नम् एका रेखैकं चिह्नं तत्र देयं, पूर्णविरामः। पुनः अर्धविरामः कमा वा, अर्धविरामः कमा अनयोः उभयोरपि प्रयोगः यत्र वाक्यस्य सर्वथा समाप्तिर्न भवति किन्तु तदन्तर्गतम् अवान्तरवाक्यमेकं समाप्यते, तदेदं प्रधानतया प्रयुज्यते। कुत्र प्रयुज्यते? यत्र वाक्यस्य सर्वथा समाप्तिः न भवति किन्तु वाक्यस्य अन्तर्गतं कस्यचित् एकस्य प्रसङ्गस्य अथवा अवान्तरवाक्यस्य समाप्तिः जायते, तत्र इदं चिह्नं
प्रधानतया प्रधान रूपेण प्रयुज्यते। कीदृशं चिह्नम्? अर्धविरामयुक्तं चिह्नम् अथवा कमा इति चिह्नम्। यथा नहि मृतेयं संस्कृतभाषा, मृतास्तु वयमेव ये नास्याः प्रभावोर्जितं महिमानं आकलयामः। अर्थात् इयं संस्कृतभाषा मृता नास्ति, मृतास्तु वयम्, वयं स्वयं मृताः स्मः, ये अस्याः संस्कृतभाषायाः प्रभावं ज्ञात्वा एतस्य महिमायाः आकलनं कर्तुं न पारयामः। अतः मृताः, मृता इयं संस्कृतभाषा नास्ति, अपि तु वयं ये संस्कृतभाषा मृता यदि कथयामः ते एव मृताः। तर्हि अत्र पश्यन्तु, न हि मृतेयं संस्कृतभाषा इति वाक्यस्य अन्तर्गतम् एकं वाक्यं वर्तते, वाक्यान्तर्गतं लघुवाक्यम्। एतस्य समाप्तिः अत्र भवति, अत एव अस्य कृते तत् कौमा इत्यस्य उपयोगः अस्माभिः कृतः वर्तते। पुनः अत्र न हि मृतेयं संस्कृतभाषा इत्यन्तरवाक्यस्य समाप्तिसूचनाय, अत्र किमस्ति? न हि मृतेयं संस्कृतभाषा, एतावद् एकं वाक्यं लघुवाक्यं भवति, तद् दीर्घवाक्यस्य आभ्यन्तरे वर्तते। दीर्घवाक्यं किं वर्तते? न हि मृतेयं संस्कृतभाषा, मृतास्तु वयमेव नास्याः, ये नास्याः प्रभावोर्जितं महिमानम् आकलयामः। एतावद् बृहद् एकं वाक्यं वर्तते, किन्तु एतस्य आभ्यन्तरे इदं लघुवाक्यं वर्तते। एतस्य सूचनार्थम् अत्र एतस्य चिह्नस्य, अर्धविराम कौमा इत्यस्य चिह्नस्य प्रयोगः कृतः वर्तते। पुनः अर्धविरामः, अर्धविरामः इत्युक्ते एतदाकारकं प्रयुज्यते, एतद् आकारः वर्तते अर्धविरामस्य। कदाचित् एतस्य निचै अत्रापि एतद् कौमा इति आगन्तुं शक्नोति, आगच्छति इति। एतद् आकारं प्रयुज्यते अर्धविरामकं चिह्नम्। एकस्मिन् वाक्ये बहूनां पदानां समवाये सति पदानां पृथक् विभागार्थम् अवलम्ब्य चिह्नस्य उपयोगः क्रियते। अस्य चिह्नस्य उपयोगः यदि एकस्मिन्नेव वाक्ये बहूनां पदानां समवायः वर्तते, किन्तु एकैकं पदं पृथक् पृथक् वर्तते, तर्हि एकैकस्य पृथक्ताम् अवलम्ब्य एतस्य चिह्नस्य प्रयोगं कुर्मः। यथा हि त्यागी कुलीनः विद्यारतः कलानां च स्थापनं भवेत् स एव नायकः प्रशस्यते। अर्थात् यः नायकः कुलीनः भवेत्, यः नायकः त्यागी भवेत्, यः नायकः विद्यारतः भवेत्, यः नायकः कलानां संस्थापकः भवेत्, स एव पूज्यः भवति। अत्र त्यागी कुलीनः विद्यारतः कलानां च स्थापनं यः कुर्यात् इति, अत्र त्यागी कुलीनः विद्यारतः इति पृथक् पृथक् शब्दाः सन्ति, पृथक् पृथक् अत्र पदानि सन्ति, एतेषां पदानां विभागार्थम् अत्र कौमा अर्धविराम इत्यस्य चिह्नस्य प्रयोगः कृतः वर्तते। तदेव लिखितम् अत्र, अत्र हि त्यागी कुलीनः इत्यादि पदानाम् अवान्तरविभागप्रकटनार्थम् अस्योपयोगः कृतोऽस्ति। अस्य चिह्नस्य उपयोगे कृते चिह्नाद् अग्रिमेण पदेन सह सन्धिकार्यं नोचितम्, यतो हि अयं विराम इत्युच्यते, विरामे च द्वयोः खण्डयोः संहिता अभावात् सन्धिकार्यस्य औचित्यं न, यथा धनमत्तो न गुरून् न पूजनीयाः स्त्रियः, न चावसरा नवसरो अर्थमनर्थं वापि नावेक्षते। अत्र अर्धविरामचिह्नस्य प्रयोगे सन्धिकार्यं न कृतम् इति प्रत्यक्षमेव। अर्थात् यत्र कौमा अथवा अर्धविरामचिह्नस्य प्रयोगः क्रियते तेन सम्बन्धितः यदि संहिता अग्रिमपदे भवत्यपि तथापि तत्र सन्धि न कार्या, सन्धि तत्र उचितं नास्ति, यतोहि पदस्य एकस्य तत्र पार्थक्यं तत्र भवति। यथा त्यागी
कुलीनः विद्यारतः अत्र विभिन्नशब्दानां पार्थक्यं वर्तते अतः एतेषु परस्परं सन्धिकार्यं न करणीयं सन्धि अत्र न भविष्यति पुनः उद्धरणचिह्नम् इनवर्टेड् कामा इति कथ्यते यत्र हि कस्यचित् भागस्य अविकलमुल्लेखः कर्तव्यो भवति तत्रेदं चिह्नम् उद्धरणीयं कीदृशं चिह्नम् अत्र चिह्नं वर्तते एतद् इन्वर्टेड् काम्मा इति चिह्नं तत्र प्रयुज्यते यत्र एकस्य भागस्य अविकलम् उल्लेखः कर्तव्यः स्यात् एकस्य भागस्य अविकलम् उल्लेखस्य आवश्यकता स्यात् तत्र एतादृशस्य चिह्नस्य प्रयोगः करणीयः यथा आचारः परमो धर्मः इति ह्यस्माकं घण्टाघोषः अत्र एकमेव वाक्यं वर्तते किम् आचारः परमो धर्मः इत्यस्माकं घण्टाघोषः किन्तु आचारः परमो धर्मः इति सुभाषितरूपेण प्रचलितं वर्तते इति मुख्यं पदम् एतस्य कृते अत्र इन्वर्टेड् कामा इति उद्धरणचिह्नम् इत्यस्य उपयोगः कृतः वर्तते तदेव अत्र लिखितम् अत्र आचारः परमो धर्म इति शास्त्रीय वाक्य परिवर्तित रूपे इत्तु इहो दाहरणीयम् अस्ति इति तद् चिह्नम् इह प्रयुक्तम् उक्ति प्रत्युक्तयोरपि तदिदं प्रयुज्यते यथा हे बालिके किं तत्र नगन्तासि राजन् अधुनैव तत्र प्रतिष्ठे पुनः शिष्टप्रयोगानुसारं द्विगुणितमपि इदं प्रयुज्यते यथा अत्र दृश्यते एतद् द्विगुणितं वारद्वयम् आरम्भे अपि पुनः वारद्वयं पश्चादपि इति अत्र द्विगुणितं दृश्यते प्रक्रमसम्बन्धसूचकं डेस् इति चिह्नं यथा भगवान् पुनरवोचत् स्वागतं वो महाभागाः अत्र भगवत् पुनर्यदवोचत् तदिह इष्ट समारंभस्य सूचनाय अग्रिम भागेन च तस्य संबंध सूचनाय योजक चिह्नम् अत्र वर्तते योजक चिह्नम् एतस्य उपयोगः यत्र द्वयोः भागयोः परस्परं योजना करणीया स्यात् तत्र एतस्य चिह्नस्य प्रयोगः करणीयः आयतरेखाकारमिदं चिह्नम् उपयुक्तम् अस्ति पूर्वमपि तथैव भवद्भिरपि एतस्य उपयोगः करणीयः यथा वा महर्षिणा मनुना धर्माचरणविषये यदुक्तं तद्यथा अत्र मनोर्वचनस्य प्रक्रमः अग्रतनेन च सम्बन्धो वक्तुरभीष्ट अर्थात् वक्तुः अत्र इच्छा वर्तते इति सूचनाय तदिदं चिह्नं प्रयुज्यते अर्थात् धर्माचरणविषये यदुक्तं तद्यथा साक्षात् किन्तु सः यः वदति सः न वदति अन्यस्य वचनं सः अत्र रेखाङ्कितं करोति अतः योजकचिह्नेन तस्य योजना अत्र कृता वर्तते पुनः यथा पापपुण्यसुखदुःखादिकर्माभ्यो जायन्ते अत्र पुण्यपापादीनां पदानां परस्परं सम्बन्धसूचनाय तदिदं चिह्नं मध्ये प्रक्षिप्तमस्ति मध्ये अर्थात् प्रयोगः कृतः वर्तते पत्रस्यायुर्भागे मार्जिनः मार्जिन् अर्थात् किञ्चित् स्थानं त्यक्तव्यं यत्र अक्षरपङ्क्तिरस्तु समाप्यते परं पदं न समाप्यते तत्र द्वितीयपङ्क्तिभागेन सह सम्बन्धसूचनाय स्वल्परेखाकारं हाइफन् तदिदं चिह्नं व्यवह्रियते अर्थात् एकमेव वाक्यं दीर्घकायं वर्तते किन्तु पङ्क्तिः समाप्यते तत्र हाइफन् इत्यस्य चिह्नस्य उपयोगः करणीयः ततः अग्रे नूतनं चिह्नं पुनः आगमिष्यति यथा रामो द्विर्नावभाष इत्याक्षरैः यत्र पङ्क्तिः पूर्यते तत्र द्वितीयपङ्क्तेरादिभागे स्थितस्य ते इत्याक्षरस्य सम्बन्धसूचनाय तदिदं चिह्नं प्रयुक्तमस्ति पुनः सम्बोधनचिह्नम् अपि कस्यापि वाक्यस्य
समाप्ति निमित्तं न भवति अपितु संबोधनं क्रियते तदिदं चिह्नं प्रायः प्रयुज्यते विज्ञे यथा कृष्ण पुनः गोपगणम् इच्छसे किं कृष्ण गोपगणम् इच्छसे किं गोपगणं त्वां पश्यसि किम् अत्र कृष्ण इति संबोधनस्य कृते संबोधनचिह्नं प्रयुक्तं वर्तते अत्र तदेव लिखितं निर्विभक्तिकं कृष्णपदं गोपपदेन न संबंधेत किंतु तदिदं संबंधपदमस्तीति सूचनाय तदिदं व्यवहृतमस्ति पुनः आश्चर्यादि प्रसंग प्रबल भाव विशेष सूचनाय अपि तदिदं चिह्नं द्विस्त्रिभिर् भज्यते वाक्यस्यान्ते दीयते यथा अहो एकस्मिन् पल एव सर्वो हिमो द्रवीभूतः हम हो कीदृग् भीषण संतापः इत्यादि अत्र वाक्येन प्रश्नार्थः प्रतिफलितो भवति तत्रान्ते प्रश्नवाचकं चिह्नम् इदं प्रयुज्यते यथा एतस्मिन् धनस्य कियान् भागो व्यथितो भवेत् कियान् भागो व्ययी भवेत् एतद्विषये चिन्तितं केनापि अतः अत्र प्रश्नवाचकं चिह्नं दातव्यम् इत्थं निबन्धस्य कृते ध्येयबिन्दवः आसन् अधुना निबन्धस्य प्रमुखघटकाः के भवन्ति तान् पश्यामः निबन्धस्य रचनाशैली क्रमबद्धविचारान् वाञ्छति अतः कस्यापि निबन्धस्य प्रमुखाः चत्वारः घटकाः भवन्ति यथा उपक्रमः उपपत्तिः दृष्टान्तः उपसंहारश्च अर्थात् चतुर्षु सोपानेषु निबन्धं पूर्णतां याति तत्र प्रथमः बिन्दुः भवति उपक्रमः उपक्रमः भूमिका नाम्ना अपि ज्ञायते यथा कस्यापि विषयवस्तुनः स्पष्टीकरणात् प्राक् तस्य प्रास्ताविकं कथ्यते तस्य अवधारणा कथ्यते तस्य सम्प्रत्ययः स्पष्टीक्रियते तदेव सम्प्रत्ययः सा एव अवधारणा उपक्रमः इति नाम्ना ज्ञायते भूमिका सर्वदैव प्रभावोत्पादिका रुचिपूर्णा च भवितव्या अस्यान्तर्गतं प्रस्तूयमानस्य विषयस्य संक्षिप्ता रूपरेखा प्रस्तूयते द्वितीयः बिन्दुः भवति उपपत्तिः उपपत्तिः निबन्धस्य द्वितीयं चरणं भवति निबन्धस्य प्रमुखः भागः वर्तते उपपत्तिः अर्थात् उपपत्ति यथा मेरुदण्डः भवति तथैव कस्यापि लेखस्य कस्यापि निबन्धस्य मुख्यः केन्द्रीयभावः भवति उपपत्तिः अस्यान्तर्गतं विविधतर्कवितर्कैः दृष्टान्तोदाहरणैः समालोचनात्मकशैल्यां विवेच्य विषयस्य उपस्थापनं क्रियते उपपत्तिः केन्द्रीयभूता भवति मेरुदण्ड इव भवति तर्हि निबन्धे यस्य विषयस्य उपस्थापनं करणीयं वर्तते मुख्यतया तस्य विषयस्य समालोचनात्मकशैल्या विवेचनात्मकशैल्या पुनः दृष्टान्त उदाहरणैः प्रतिपुष्टिपूर्वकम् उपपत्तौ उपस्थापनं क्रियते तृतीयः बिन्दुः भवति दृष्टान्तः सामान्यतः अस्मिन् उपपत्तौ समर्थितस्य विषयस्य प्रमाणीकरणं पुरावृत्तेः आधुनिक उदाहरणैश्च क्रियते अन्तिमः बिन्दुः भवति उपसंहारः कस्यापि निबन्धस्य साररूपेण अस्माभिः किं प्राप्तम् इति उपसंहारे पूर्ववर्णितस्य विषयस्य सारांशः प्रस्तूयते अधुना मनोरञ्जनम् इत्यस्मिन् विषये निबन्धलेखने ध्येयबिन्दवः इतः प्राक् निबन्धलेखने ध्येयबिन्दवः के सन्ति तस्य अस्माभिः ज्ञानं कृतं तर्हि मनोरञ्जनं विषयम् आदाय निबन्धः लेखनीयः चेत् अत्र ध्येयबिन्दवः के भवेयुः तदधुना अस्माभिः ज्ञास्यते यथा उपक्रमः मनोरञ्जनविषयम् आदाय अत्र निबन्धः लेखनीयः चेत् एतस्य भूमिकायां मनोरञ्जनशब्देन कः आशयः मनोरञ्जनस्य कीदृशी प्रकृतिः मनोरञ्जनेन लाभः मनोरञ्जनेन लाभः कः भवति इत्यादयः विषयाः निरूपणीयाः
अर्थात भूमिका यथा भवति तथैव मनोरंजन शब्दस्य आशयः, मनोरंजनस्य प्रकृतिः, मनोरंजनेन लाभाः इति भूमिका रूपेण लेखनीयः। एकं पृष्ठम् अथवा एकं पैराग्राफ इति उच्यते। तावद् भूमिका स्पष्ट रूपेण प्रभावयुक्ता भवितव्या। पुनः उपपत्तिः। अस्मिन् सोपाने भूमिकायां निर्दिष्टाः विषयाः विस्तारं प्राप्नुवन्ति। प्रकृतविषयानुरूपम् अत्र मनोरञ्जनस्य आवश्यकता, मनोरञ्जनस्य साधनानि, मनोरञ्जनस्य उपयोगिता, मनोरञ्जनेन लाभः, मनोरञ्जनस्य प्रकाराः इत्यादि विषयाः वर्णिताः भविष्यन्ति। उपपत्तिः किमस्ति? मुख्यः भागः वर्तते, मेरुदण्डः वर्तते। अत्रैव निबन्धस्य मुख्यविषयाः आगच्छन्ति। तर्हि यदि मनोरञ्जनविषयमादाय निबन्धः लेखनीयः चेत् मनोरञ्जनस्य आवश्यकता, मनोरञ्जनस्य साधनानि, मनोरञ्जनस्य उपयोगिताः, मनोरञ्जनेन लाभाः, मनोरञ्जनस्य प्रकाराः इत्यादि सर्वेपि विषयाः क्रमबद्धरीत्या अत्र आगमिष्यन्ति। पुनः तृतीयः बिन्दुः वर्तते दृष्टान्तः। दृष्टान्ते पूर्वाचरितैः उदाहरणैः वर्णितांशस्य प्रमाणीकरणं क्रियते। अतः प्रकृतविषयानुरूपम् अत्र परम्परागतमनोरञ्जनस्य साधनानां यथा नाट्यशास्त्रस्य, भासनाटकचक्रस्य, दशरूपकाणाम् उदाहरणं दातव्यम्। अर्थात् मनोरञ्जनस्य आवश्यकता, मनोरञ्जनस्य साधनानि इत्यादीनि प्राक्काले अपि प्रचलितानि आसन्, अधुना अपि प्रचलितानि सन्ति इति। पुनः उपसंहारः। उपसंहारे पूर्ववर्णितस्य विषयस्य सारांशः प्रस्तूयते। अतः प्रकृतविषयानुरूपम् अत्र निश्चप्रचं मनोरञ्जनस्य आवश्यकता वर्तते इति उद्घोषयिष्यते। मुख्यः विषयः आसीत् मनोरञ्जनम्, अत्र मनोरञ्जनस्य आवश्यकता वर्तते एव इति अत्र उद्घोषः करिष्यते उपसंहारे। पुनः मनोरञ्जनविषयम् आदाय अधुना लघुनिबन्धमेकं पश्यामः। यथा अस्माभिः चर्चा कृता आसीत् यत् के विषयाः आगमिष्यन्ति, तथैव अत्र प्रथमः यद् अस्ति उपक्रमः, तदेव भूमिका नाम्ना ज्ञायते। भूमिकारूपेण अत्र लिखामः, यथा मनुष्यः कार्यशीलः प्राणिः वर्तते, सः सर्वदा सम्पूर्णेऽपि दिवसे भिन्नभिन्नकार्येषु संलग्नः भवति। सायं यदा सः कार्यमुक्तः भवति तदा सः परिश्रान्ततां अनुभवति। तस्मिन् समये तस्मै परिश्रान्ततायाः शमनार्थं मनोरञ्जनस्य महती आवश्यकता वर्तते। जीवने मनोरञ्जनस्य तादृशी एव भूमिका वर्तते यादृशी भूमिका भोजने लवणस्य अवलेहस्य च भवति। भोजने यथा क्षुधायाः, भोजनेन यथा क्षुधायाः तृप्तिः जायते, तृप्तिः भवति, तथैव मनोरञ्जनेन जीवने नूतनः उत्साहः, नूतना स्फूर्तिः, नूतना शक्तिश्च समागच्छति। इत्थम् अत्र प्रभावपूर्णं वर्तते मनोरञ्जनस्य प्रास्ताविकं, प्रस्तावना, तदेव भूमिका अथवा उपक्रमरूपेण ज्ञायते, उपक्रमः इति। अधुना विषयोपस्थापनम्। उपपत्तिः यद्वर्तते तदेव विषयोपस्थापनस्य स्वरूपं वर्तते। उपपत्तौ एव मुख्यविषयस्य उपस्थापनं क्रियते, अत एव विषयोपस्थापनम् इत्यत्र ब्रेकेट् मध्ये लिखितं वर्तते। वस्तुतः विषयोपस्थापनम् इति निबन्धे न लेखनीयम्, अत्र वयं शैलीं पश्यामः, अत एव केवलम् उदाहरणार्थम् अत्र लिखितमस्ति। भवद्भिः निबन्धे विषयोपस्थापनम् इति शब्दः न लेख्य। विषयोपस्थापनं वर्तते, सर्वेषां जनानाम् अभिरुचिः, अभिवृत्तिश्च समाना न भवति, अतः मनोरञ्जनस्य साधनान्यपि मानवीयप्रकृतेः, अभिरुचेः, अभिवृत्तेश्चानुगुणं भिन्नभिन्नानि भवन्ति। प्रमुखतः प्रकृतेः अनुरूपं मनोरञ्जनस्य भेदः द्विविधः वर्तते।
सकारात्मक प्रभावयुक्त मनोरंजनम नकारात्मक प्रभावयुक्त मनोरंजनंच। अर्थात मनोरंजनम द्विविधम भवति, एकेन सकारात्मक प्रभाव आपतति, द्वितीयेन च नकारात्मक प्रभाव आपतति। अत्र प्रथमः मनोरंजनस्य नकारात्मक प्रभाव कीदृशः भवति तत्पश्यामः। नकारात्मक प्रभावयुक्तैः मनोरंजनैः अंशकालिकी संतुष्टिः पुनः दीर्घकालिकी हानिश्च जायते। नकारात्मक मनोरंजनेस्मिन् द्युतक्रीडा, मद्यपानं, वेश्यागमनं इत्यादिकानि मनोरंजनस्य साधनानि सन्ति, इत्यादीनि मनोरंजनानि अस्मिन् क्षेत्रे समागच्छन्ति। येन अंशकालिकी संतुष्टिः तु भवति किन्तु दीर्घकालस्य कृते हानिः जायते मानवस्य। एतादृशानि मनोरंजनानि मानवस्य उत्थानाय न सन्ति अपि तु तस्य अधोगति नयने समर्थाः सन्ति। अतः एतादृशं मनोरंजनं न करणीयम्। पुनः मनोरंजनस्य सकारात्मकः प्रभावः कीदृशः? सकारात्मकेभ्यः मनोरंजनेभ्यः मानवीय मस्तिष्कस्य बुद्धेः अधिगमस्य अभिवृत्तेः तर्कणः सृजनात्मक क्षमतायाः योग्यतायाश्च विकासो जायते। पश्यन्तु मनोरंजनेन कियत् लाभः वर्तते। तेन मस्तिष्कस्य विकासः भवति, बुद्धेः विकासः भवति, अधिगमस्य वृद्धिर्जायते। अधिगमम् इति शिक्षणं, नूतननूतनपरिस्थितयः मनोरञ्जनेभ्यः अपि समागच्छन्ति, तेभ्यः मानवः ज्ञानार्जनं करोति इति अधिगमस्य अभिवृत्तेः सकारात्मक अभिवृत्तिं मानवस्य जागर्ति विभिन्नक्षेत्रेषु मनोरञ्जनमाध्यमेन। अतः अभिवृत्तेः पुनः तर्कणः तर्कक्षमतायाः सृजनात्मकक्षमतायाः नूतन किमपि सृजनं करणीयम् इति सृजनात्मकक्षमता, पुनः योग्यतायाः तावत् कर्तुं मानवे इतोपि योग्यता आगच्छति, इत्येतेषां विकासः सकारात्मकेभ्यः मनोरञ्जनेभ्यः जायते। सकारात्मकमनोरञ्जनेस्मिन् दूरदर्शनं, चलचित्रदर्शनं, क्रीडा, देशाटनं, भ्रमणं, सांस्कृतिककार्यक्रमस्य दर्शनं, नाटकानां दर्शनं, नाटकेषु अभिनयः, नृत्यं, पर्वोत्सवानाम् आयोजनं, भागग्रहणं वा जन्तुशालाभ्रमणं, चित्राङ्कनं, विविधभोज्यपदार्थानां निर्माणं, सामाजिककार्येषु योगदानं चेत्यादीनि स्वस्थमनोरञ्जनस्य साधनानि सन्ति, साधनेषु समागच्छन्ति। एतेभ्यः सकारात्मकेभ्यः मनोरञ्जनेभ्यः मानवस्य सर्वविधपरिश्रान्तता परिसमाप्तिं प्रति गच्छति, समाप्यते। अतः मनोरञ्जनार्थम् अस्माभिः दूरदर्शनं द्रष्टव्यं, चलचित्रं यद् शिक्षाप्रदं स्यात् तादृशं चलचित्रं द्रष्टव्यं, क्रीडा करणीया, क्रीडाक्षेत्रेषु गत्वा सर्वविधशारीरिकमानसिकपरिश्रान्ततायाः शमनं क्रीडामाध्यमेन भवति। अतः क्रीडा करणीया। क्षेत्राटनं, क्षेत्रेषु अटनं, क्षेत्रेषु भ्रमणं, जनाः अद्यत्वे टूर् गच्छन्ति, तदेव क्षेत्राटनम् इति करणीयं। पुनः भ्रमणं विभिन्नक्षेत्रेषु अथवा यत्र सन्ति तत्रैव भ्रमणं करणीयं, सायं गत्वा किञ्चित् आपणे एव भ्रमणं कृत्वा आगच्छामः, तेनापि मनोरञ्जनं जायते। पुनः सांस्कृतिककार्यक्रमस्य दर्शनं, क्वचित् सांस्कृतिककार्यक्रमाः भवन्ति, तेषां दर्शनं करणीयं। पुनः नाटकानां दर्शनं, नाटकानां क्वचित् आयोजनं भवति, नाटकदर्शनं करणीयं। पुनः नाटकेषु अभिनयः करणीयः, स्वयं पात्रत्वेन नाटकेषु भागः ग्रहणीयः। नृत्यं करणीयं, पर्वोत्सवानाम् आयोजनं करणीयम् अथवा पर्वोत्सवाः यत्र आयोजिताः सन्ति तत्र भागग्रहणं करणीयं। पुनः जन्तुशाला भ्रमणं करणीयं, जन्तुशाला इति विभिन्न एतस्य कृते यथा किमस्ति अजायब घर इति कथ्यते अथवा चिडियाघर, तर्हि जन्तुशालायाः भ्रमणं करणीयं। पुनः चित्राङ्कनं, चित्रनिर्माणं करणीयं। पुनः विविधभोज्यपदार्थानां निर्माणं करणीयं। यदि मनोरञ्जनस्य उत्तमं साधनम् इदं, पाकशालायां गत्वा पाककार्यं करणीयं, नूतननूतनवस्तूनां निर्माणं करणीयं। पुनः सामाजिककार्येषु योगदानं,
मानवः सामाजिकः प्राणी वर्तते, समाजाय तस्मै किमपि करणीयम्, अतः सामाजिक कार्येषु अपि योगदानं करणीयम् इत्यादीनि स्वस्थमनोरञ्जनस्य साधनानि भवन्ति। पुनः वर्णितांशस्य प्रतिपुष्टिः इति भवद्भिः लेखे न लेखनीयम्, अत्र अस्माभिः प्रतिपुष्टिः क्रियते। दृष्टान्तरूपेण मनोरञ्जनं मानवीयजीवनस्य आधारः वर्तते, यस्य साहाय्येन मानवः आत्मनः श्रान्तताम् अपसार्य पुनर्नवतां प्राप्नोति। प्राचीनकाले अपि मनोरञ्जनस्य आधुनिकानि साधनानि न आसन्, तदा अपि मनोरञ्जनस्य आवश्यकताम् अनुभूय एव नाट्यशास्त्रस्य आदिमः आचार्यः भरतः नाट्यशास्त्रस्य प्रयोजनं निरूपयन् निगदति, धर्म्यं यशस्यमायुष्यं हितं बुद्धिविवर्धकं लोकोपदेशजनकं नाट्यमेतद् भविष्यति। अर्थात् धर्म्यं यशस्यमायुष्यं हितं बुद्धिविवर्धनं पुनः लोकाय उपदेशकरम् इदं नाट्यं भविष्यति। इतोपि वदति, दुःखार्तानां श्रमार्तानां शोकार्तानां तपस्विनां विश्रान्तिजननं लोके नाट्यमेतद् भविष्यति। अर्थात् ये जनाः दुःखिताः सन्ति, ये जनाः श्रमार्ताः सन्ति, परिश्रान्ताः सन्ति, पुनः ये शोकार्ताः सन्ति, ये तपस्विनः सन्ति, तेषां विश्रान्तिजननं विश्रान्तेः कृते इदं नाट्यं भविष्यति। इत्थं पूर्वमपि मनोरञ्जनं देशस्य लोकस्य बुद्धेः विवर्धनार्थम्, उपदेशजननार्थं, दुःखानां शमनार्थं, परिश्रान्तेः अपशमनार्थं भवति स्म। अधुना अपि तथैव मनोरञ्जनस्य उपयोगः अस्माभिः करणीयः इति इत्यनेन दृष्टान्तेन विषयस्य पुष्टिं कुर्मः। पुनः सारांशः, इत्थं सारांशतः वक्तुं शक्यते यत् मनोरञ्जनं परिश्रान्तताम् अपसार्य मानवेभ्यः पुनर्नवीनं जीवनशक्तिं ददाति। अतः मानवीयजीवने एतस्य मनोरञ्जनस्य महती आवश्यकता अनिवार्यता च वर्तते। उपसंहारत्वेन वक्तुं शक्यते यत् निबन्धस्य रचनाशैली क्रमबद्धविचारान् वाञ्छति। कस्यापि निबन्धस्य प्रमुखाः चत्वारः घटकाः भवन्ति, यथा उपक्रमः, उपपत्तिः, दृष्टान्तः, उदाहरणस्य। उपसंहारः तदेव उपसंहारस्य। अत्रापि वयं मनोरञ्जनविषयमादाय एकं निबन्धं दृष्टवन्तः, तत्रापि भूमिका आसीत्, पुनः विषयो विस्थापनं यदासीत् तदेव उपक्रमः, पुनः दृष्टान्तरूपेण उदाहरणेन प्रतिपुष्टिः विषयस्य आसीत्, पुनः सारांशरूपेण तस्य निबन्धस्य उपसंहारः आसीत्। इत्थम् अत्र अस्माभिः मनोरञ्जनविषयम् आदाय निबन्धलेखनस्य शैली दृष्टा। मनोरञ्जनेभ्यः मानवीयमस्तिष्कस्य बुद्धेः अधिगमस्य अभिवृत्तेः तर्कणः सृजनात्मकक्षमतायाः योग्यतायाश्च विकासो जायते। मनोरञ्जनं मानवीयजीवनस्य आधारः वर्तते, यस्य साहाय्येन मानवः आत्मनः परिश्रान्तताम् अपसार्य पुनर्नवतां प्राप्नोतीति सारांशः अपि प्राप्तः। अधुना एतावदेव उक्त्वा एतं विषयम् अत्रैव उपसंहरामः। अग्रिमपर्याये द्वितीयं विषयम् आदाय पुनः पठिष्यते। धन्यवादः।